ॐ अस्य श्री दशमहाविद्यास्तोत्रम् श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्ग दुर्लभं तारिणी पदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तव प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्रतारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयां मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्व
विद्यामन्त्रविशोधिनीं प्रणमामिं जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितिं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तव पाठात् भुजङ्गिनी। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मा सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं
महाकालप्रपूजितां प्रणमामिं जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामिं जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मा सुरेश्वरीं
प्रणमामिं जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामिं जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नबालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामिं जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचिर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि
सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभुजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मा सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिश्च स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि
शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगन्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मा सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति
ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तव प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि
तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तव पाठात् भुजङ्गिनी। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्ग दुर्लभं तारिणी पदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तव प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मासुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयां मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं
सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामिं जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितिं। कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने। निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तव पाठात् भुजङ्गिनी। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो। श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो। कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं। मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं। श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं। मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं। श्मशानसाधनं योनि साधनं ब्रह्मसाधनं। क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं। तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि। नमस्ते कालिके काल महाभयविनाशिनि। शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं। जगन्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं। करालं विकटां घोरां मुण्डमालाविभूषितां। हराचीर्तां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां। हरिप्रियायां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम्। उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां। श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मा सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालां बलागणविभूषितां। शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यां नित्यां गुणवर्जितां। सगुणां निर्गुणां ध्येयां मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं।
महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामिं जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्ज मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामिं जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगन्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र
पूर्णा पद्मा सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल महाभयविनाशिनि शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां
मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभुजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मा सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननत् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षदायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर श्रीशिव उवाच दुर्लभं तारिणीमार्ग दुर्लभं तारिणीपदं मन्त्रार्थमन्त्रचैतन्यं दुर्लभं स्वसाधनं श्मशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्तिं साधनं मुक्तिसाधनं तौ प्रसादाद्वेवेसि सर्वाः सिद्धयन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काल
महाभयविनाशिनी शिवे रक्ष जगद्रात्रि प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगन्मोक्षकरीं विद्यां जगत्सृष्टिविधायिनीं करालं विकटां घोरां मुण्डमालाविभूषितां हराचीर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियायां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीम् उग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गी श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रभूजितां श्रीं दुर्गां धनदा मन्त्र पूर्णा पद्मा सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां बलागणविभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां नित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोकजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टां दशभुजां शुभां त्रिपुरेशिं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालाञ्च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दितीं कुजवारे चतुर्श्याम मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिस्या स्तोत्रपाठसिद्धिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठान्धि तन्त्रसिद्धिरनुत्तमां जागर्ति सततं चण्डे स्तवपाठात् भुजङ्गिनी इति मुण्डमाला तन्त्रोक्तं दशमः पटलान्तर्गतं दशमः विद्यास्तोत्रं सम्पूर्णम्।